पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां। ध्यानेनानेन तां ध्यात्या नानागुणसमन्विताम्। अस्य श्री सौभाग्यलक्ष्मीकवच महामन्त्रस्य ब्रह्म ऋषिः, गायत्री छन्दः, श्री सौभाग्यलक्ष्मी देवता, श्री सौभाग्यलक्ष्मी प्रीत्यर्थे श्री सौभाग्यलक्ष्मी कवचस्तोत्रजपे विनियोगः। महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदम्।